ओम श्रीगुरुभ्यो नमः। हरिः ओम्। प्राक्कक्षायां बलवदनिष्ठ अननुबन्धित्वे विद्यर्थत्वं न स्वीक्रियते चेत् नैयायिकैः यद्दूषणमुक्तं तदस्मन्मते नास्ति, मीमांसकमते नास्ति इत्यंशं निरूपयितुम् उपोद्घातत्वेन विधिना क्व इष्टसाधनत्वस्य आक्षेपः क्रियते, क्व अनिष्टसाधनत्व अभावस्य आक्षेपः क्रियते इत्यंशः निरूपितः आसीदिति भावप्रकाशे अयमंशः अस्माभिर्दृष्टः आसीत्। इदानीं पुनः तत्रैव विशेषतः अग्रे चिन्त्यते। अनिष्टसाधनताभावज्ञानस्य प्रवृत्तो उपयोगः अस्ति इत्युक्तम्। कथम् अनिष्टसाधनत्वाभावज्ञानस्य प्रवृत्तोपयोगः सम्भाव्यते इत्येवम् इदानीम् अत्र विचार्यते। ननु प्रतिबन्धकस्य अनिष्टसाधनताज्ञानस्य सत्त्वात् कथं प्रवृत्तिः इत्यतः प्रवृत्तो हीति इत्येवम्। प्रवृत्तो हि अप्रामाण्यज्ञान अनास्कन्दित अनिष्टसाधनता ज्ञानमेव द्वेषबलवत्तादशायां प्रतिबन्धकम् इत्यस्ति। तस्याः पङ्क्तेः अवतरणिका अस्ति। प्रतिबन्धकस्य अनिष्टसाधनता ज्ञानस्य सत्त्वात् निषेधेन अनिष्टसाधनता ज्ञानम् आक्षिप्तमस्ति। तद् अनिष्टसाधनता ज्ञानं प्रवृत्तिं प्रति प्रतिबन्धकम्। तर्हि इदानीं भवता कथमत्र प्रवृत्तिरुपपादयितुं शक्यते इति। अतः एवं शङ्का प्रवृत्तो हीति। अप्रामाण्यज्ञानेन अनास्कन्दितं अनिष्टसाधनता ज्ञानं तदेव प्रवृत्तो प्रतिबन्धकम्। तथा च अप्रामाण्यज्ञानाभावविशिष्ट अनिष्टसाधनता ज्ञानं प्रवृत्तिं प्रतिबध्नाति इत्यंशः सिद्धः। अप्रामाण्यज्ञानेन अनास्कन्दितं यदनिष्टसाधनता ज्ञानं तदेव प्रवृत्तो प्रतिबन्धकम्। शुद्धम् अनिष्टसाधनता ज्ञानं प्रवृत्तो प्रतिबन्धकमिति न तथा उच्यते चेत् व्यभिचारः स्यात्। कथम्? अनिष्टसाधनता ज्ञानं पूर्वमासीत् चेदपि यद् मम पूर्वम् अनिष्टसाधनता ज्ञानमासीत् तद् भ्रमात्मकम् इति यदि पुरुषः चिन्तयति, कदाचित् भ्रमेणापि अनिष्टसाधनता ज्ञानं भवति। अतः तत्र यदि अप्रामाण्य ज्ञानं वर्तते, भ्रमात्मकतत्त्वनिश्चयः यदि वर्तते, पूर्वोत्पन्नं मम यत् ज्ञानम् अनिष्टसाधनता ज्ञानं तद् भ्रमात्मकमिति यदि निश्चिनोति, तर्हि अनिष्टसाधनता ज्ञानमस्ति चेदपि न भविष्यति, प्रवृत्तेः प्रतिबन्धो न भविष्यति। यत् प्रवृत्तेः प्रतिबन्धकं निरूपितम् अनिष्टसाधनता ज्ञानं तदस्ति चेदपि प्रवृत्तेः प्रतिबन्धो न भवति। नाम प्रवृत्तिः उत्पद्यते एव इति स्थितिरायाति इति। प्रतिबन्धप्रतिबन्धकभावे व्यभिचारः, कार्यकारणभावेऽप्यस्ति एव। प्रतिबन्धक अस्ति चेदपि कार्यं जायते। प्रतिबन्धकाभावः कारणं, प्रतिबन्धकाभावो नास्ति, प्रतिबन्धकः अस्ति चेदपि कार्यं जातम् इति। प्रतिबन्धकाभाव स्य कार्यं प्रति कारणत्वेपि व्यभिचारः अस्ति इति। अतः शुद्धम् अनिष्टसाधनता ज्ञानं प्रवृत्तिं प्रति प्रतिबन्धकमिति न स्वीक्रियते, अपि तु अप्रामाण्यज्ञानेन अनास्कन्दितं यदनिष्टसाधनता ज्ञानं तदेव प्रवृत्तिं प्रति प्रतिबन्धकमिति स्वीक्रियते। नाम कः आशयः? तत्र यत् मम ज्ञानमस्ति तद् भ्रमात्मकम् इति मम ज्ञानं नापेक्षते। मम ज्ञानं भ्रमात्मकमिति यदि ज्ञानं नास्ति, तत् भ्रमात्मकमिति निश्चेतव्यमिति निर्बन्धः नास्ति। भ्रमात्मकम् इति ज्ञानम् इति नास्ति चेदलं तावन्मात्रेण प्रवृत्तेः प्रतिबन्धो भवति इति। विशिष्टम् अनिष्टसाधनता ज्ञानं प्रवृत्तिं प्रति प्रतिबन्धकम्। विशिष्टं नाम अप्रामाण्यज्ञान अनास्कन्दितत्व रूपविशेषणविशिष्टं यदनिष्टसाधनता ज्ञानम् एव प्रवृत्तौ प्रतिबन्धकम्। तथा च अप्रामाण्यज्ञानाभाव विशिष्ट अनिष्टसाधनता ज्ञानं प्रवृत्तिं प्रतिबध्नाति इति सिद्धम्। अप्रामाण्यज्ञान अनास्कन्दितम् इत्यस्य अर्थोक्त अप्रामाण्यज्ञानाभाव विशिष्ट पूर्वोत्पन्नम् अनिष्टसाधनता ज्ञानम् अप्रामाण्यम् इति तादृश ज्ञान अभाव विशिष्ट अनिष्टसाधनता ज्ञानं किं करोति? प्रवृत्तिं प्रतिबध्नाति इत्येवम्। प्रकृते निषेधोत्तर विधिवाक्यजन्य ज्ञानं निषेधवाक्य अवगत अनिष्टसाधनता ज्ञाने अप्रामाण्य ज्ञानं सम्पाद्य विशिष्ट प्रतिबन्धकाभावं सम्पादयति।
प्रकृते इदानीं कथमस्ति निषेधेन अनिष्टसाधनताज्ञानं जातं तदुत्तरकालिक अभ्युनज्ञाविधिना यत् पूर्वोत्पन्नम् अनिष्टसाधनताज्ञानं तत् वपाहोमोत्तरकालेऽपि अस्ति इति अंशे अप्रामाण्यम् आक्षिपति। तर्हि विशिष्टाभावः सम्पादयितुं शक्यते, विशिष्टस्य प्रतिबन्धकस्य अभावः सम्पादयितुं शक्यते। निषेधोत्तरविधिवाक्यजन्यज्ञानं निषेधेन अनिष्टसाधनताज्ञानं जातं तदुत्तरकाले यः विधिः वपायां हुतायाम् इति विधिः तादृशविधिवाक्यजन्यं ज्ञानं किं वपाहोमोत्तरकालिकदीक्षितान्नभोजनम् अनिष्टसाधनत्वाभाववत् इत्येवं ज्ञानं तादृशज्ञानं निषेधवाक्यावगत अनिष्टसाधनता ज्ञाने निषेधवाक्येन दीक्षितान्नभोजनत्वावच्छिन्नम् अनिष्टसाधनम् इत्येवं यदवधारितं तादृशज्ञाने निषेधवाक्य प्रयुक्त अनिष्टसाधनत्वज्ञाने अप्रामाण्यज्ञानं सम्पादयति। निषेध उत्तरवाक्यजन्यज्ञानम् अप्रामाण्यं सम्पादयति भावाभावरूपविरुद्धार्थबोधकत्वम् अस्ति इति तत्र। यद्यपि विशेषतावच्छेदकम् ईषत् एतदस्ति किमस्ति न्यूनमधिकमस्ति। निषेधस्थले दीक्षितान्नभोजन दीक्षित अन्नभोजनत्वं विशेषतावच्छेदकम् अत्र तु अपाहोमोत्तरकालिकदीक्षितान्नभोजनत्वम् इति विशेषतावच्छेदकम् ईषत् भिद्यते चेदपि तत्र प्रतिबन्धक नाम प्रामाण्याक्षेपकत्वं तु अस्त्येव, तत्र लोकानुभवसिद्धमेव इति। तत्र कथं भवति दीक्षितान्नभोजनम् अनिष्टसाधनमिति ज्ञानम् अप्रमा इत्येवं सम्पादयति। दीक्षितान्नभोजनम् अनिष्टसाधनम् इति निषेधजन्य नाम निषेधवाक्य वाक्यप्रयुक्तं ज्ञानं दीक्षितान्नभोजनम् अनिष्टसाधनज्ञानम् अनिष्टसाधनम् इति ज्ञानं तद्यन्निषेधवाक्यजन्य अनिष्टसाधनताज्ञानं तज्ज्ञानम् अप्रमा इति एव गृह्यते। अतः अनिष्टसाधनताज्ञानं किं जातम् अप्रामाण्यप्रकारकज्ञानविशेष्यं जातं, नाम अप्रामाण्यज्ञान आस्कन्दितमेव जातम्। अतः विशिष्टप्रतिबन्धकाभावं सम्पादयति। विशिष्टप्रतिबन्धकाभावो नाम अप्रामाण्यज्ञान अनास्कन्दितत्वरूपविशेषण अभावविशिष्ट अनिष्टसाधनत्वज्ञानं प्रतिबन्धकम् इत्यत्र यदुक्तं तादृशविशिष्टप्रतिबन्धकस्य अभावः, यतोहि विशेषणमेव नास्ति इदानीम् इति कृत्वा अभावः, तम् अभावं सम्पादयति इत्येवं वक्तुं शक्यते। अतः प्रवृत्तिर्निराबाधा इत्याशयः। आहत्य अनिष्टसाधनत्वाभावज्ञानेन पूर्वावधारित अनिष्टसाधनत्वज्ञाने अप्रामाण्यमाक्षिप्यते चेत् अप्रामाण्यज्ञान अनास्कन्दित अनिष्टसाधनताज्ञानमिदानीं नास्ति, आस्कन्दितमेव जातम् इत्येवं रीत्या प्रवृत्तौ उपयोगः प्रतिबन्धक अभावः यः वर्तते तादृश अभावप्रतियोगी यः प्रतिबन्धकः तस्य च यः उत्तेजकः तादृश उत्तेजक एतत् उत्तेजकाभावसम्पादकत्वम् अस्ति इत्येवम्। न उत्तेजकसम्पादकत्वमेव अस्ति, क्षन्तव्यः उत्तेजकाभावः इति न, उत्तेजकसम्पादकत्वमेव अस्ति, विशेषणाभावसम्पादकत्वम् अस्ति, नाम उत्तेजकसम्पादकत्वमेव अस्य अस्ति इति कृत्वा परम्परया प्रवृत्त्युपयोगित्वं वक्तुं शक्यते। तस्मात् अतः प्रवृत्तिर्निराबाधः, प्रवृत्तिः न बाधिता भवति, प्रवृत्तिर्भवत्येव इति अभिप्रायः। प्राचीनकर्मानुरोधेनाः द्वेषबलवत्तेति। द्वेषबलवत्तादशानाम् इति तत्र लिखितमस्ति। द्वेषबलवत्तादशानमित्यस्य का अपेक्षा इति अस्माभिः पूर्वमेव दृष्टं, यतोहि इदं बलवदनिष्ठ अनुबन्धित्वापेक्षा भिन्नं किञ्चित् नास्ति। अनिष्टसाधनत्वं कदाचित् क्वचित् प्रतीयते, कदाचित् क्वचित् न प्रतीयते, तस्मात् तथा उक्तमस्ति इति। अतः प्राचीनकर्मानुरोधेन द्वेषबलवत्तेति फलितार्थमाह ततश्चेति। अतश्च तेन अप्रामाण्यनिश्चये विशिष्टाभावसम्पादकतया तस्य प्रवृत्तोपयोगः सुलभः एव। फलितार्थमाह इत्यस्य विशेषतः
अनिष्टसाधनत्वाभावस्य भावज्ञानस्य क्व उपयोगः इति चिन्त्यमानमासीत्। तत्र अनिष्टसाधनत्वज्ञाने अप्रामाण्याक्षेपः भवति, तेन विशिष्टाभावः सम्पाद्यते इत्याद्युक्तम्, अतः तत्र निगमनमुच्यते इति। इत्येवम्। फलितार्थमाह अतश्चेति निरुक्तार्थसिद्धेरित्यर्थः। निरुक्त अर्थसिद्धिः अस्ति इति कृत्वा इत्यस्माद् हेतोः तेन विधिवाक्यज्ञानेन प्रामाण्यनिश्चये निषेधवाक्यावगत अनिष्टसाधनताज्ञाने अप्रामाण्यनिश्चये। अतश्च तेन अप्रामाण्यनिश्चये इत्यस्ति। तस्य तेन इत्यनेन किं ग्राह्यम् इति चेत् विधिवाक्यज्ञानेन, विधिवाक्यज्ञानेन अप्रामाण्यनिश्चये नुतायां वपायां दीक्षितस्यान्नमश्नीयादिति विधिवाक्यज्ञानेन निषेधवाक्यावगत अनिष्टसाधनता ज्ञाने अप्रामाण्यम् इति निश्चितं चेत् विशिष्टाभावसम्पादकतया अप्रामाण्यज्ञानाभावरूप विशेषणाभावप्रयुक्त विशिष्टाभावसम्पादकतया अप्रामाण्यज्ञान अनास्कन्दितत्वम् अपेक्षते। तदेव अप्रामाण्यज्ञानाभावः इत्युक्तम्। अप्रामाण्यज्ञानाभावो नाम अप्रामाण्यज्ञान अनास्कन्दितत्वमित्यर्थः भवति। तत् अतः अप्रामाण्यज्ञान अभावरूपं यद् विशेषणं तादृशविशेषणाभावप्रयुक्त विशिष्टाभावः अत्र पूर्वोक्तरीत्या भवति इति कृत्वा एवं विशिष्टाभावसम्पादकतया तस्य उपयोगः अङ्गीकर्तुं शक्यते इति भावः। अप्रामाण्यज्ञानाभावः विशेषणम् अत्र उक्तम्। अप्रामाण्यज्ञानाभावरूपविशेषणम् इत्युक्तम् अत्र विशेषतः अप्रामाण्यज्ञानाभावः अत्र विशेषणं वर्तते। तस्य विधिवाक्यावगत अनिष्टसाधनत्वाभावज्ञानस्य तस्य प्रवृत्त उपयोगः सुलभः एव इत्यस्ति। तस्य नाम विधिवाक्यावगतं यद् अनिष्टसाधनत्वाभावज्ञानं तस्य प्रवृत्त उपयोगः एवं परम्परया वक्तुं शक्यते इति। प्रवृत्तौ कस्मिन् विषये प्रवृत्तिः इत्येतदर्थमुक्तम्। वपाहोमोत्तरदीक्षितान्न भोजने प्रवृत्तौ। वपाहोमोत्तरकालिक यद् दीक्षितान्न भोजनं तादृशभोजनसम्बन्धिनी या प्रवृत्तिः तस्यां प्रवृत्त उपयोगः वक्तुं शक्यते इत्येवम्। एवञ्च दीक्षितान्नभोजनस्य वेदबोधित अनिष्टसाधनताकत्वात् अधर्मत्वमेव। वेदबोधित अनिष्टसाधनत्वं दीक्षितान्नभोजने न दीक्षितस्यान्नमश्नीयादित्यस्ति इति कृत्वा दीक्षितान्नभोजने अधर्मत्वम् अस्त्येव, अधर्मत्वमेव। वपाहोमोत्तरदीक्षितान्नभोजनस्य वेदबोधित इष्टसाधनताकत्वाभावात् न धर्मत्वं नाप्यधर्मत्वम् अधर्मलक्षणाक्रान्तत्वाभावात्। वपाहोमोत्तरकालिकं यद् दीक्षितान्नभोजनं तत्र वेदबोधित इष्टसाधनताकत्वं नास्ति। वेदेन इदानीमेव उक्तम् इष्टसाधनत्वस्य आक्षेपः न क्रियते रागतः एव तत्र इष्टसाधनत्वम् अवधारितमस्ति इति कृत्वा। अतः तत्र वेदबोधित इष्टसाधनताकत्वं नास्ति इति कृत्वा धर्मत्वं नास्ति। अस्तु, तर्हि अधर्मत्वं वा? यतोहि वपाहोमात् पूर्वं तु अधर्मत्वमासीत् चेत् नाप्यधर्मत्वम् अधर्मलक्षणाक्रान्तत्वाभावात् अधर्मलक्षणस्यापि समन्वयो न भविष्यति। किमर्थम् इति चेत् वेदबोधित अनिष्टसाधनताकत्वमस्ति चेत् अधर्मत्वम्। वेदेन अनिष्टसाधनत्वं यद्यपि बोधितं चेदपि सर्व दीक्षित अन्नभोजनत्वावच्छेदेन अनिष्टसाधनत्वं बोधितं चेदपि हुतायां वपायाम् इत्यनेन विधिना वपाहोमोत्तरकालिक अत्र दीक्षितान्नभोजने एतन्न उक्तं किम् अनिष्टसाधनत्वं नास्ति इत्येव उक्तमस्ति। तर्हि अधर्मलक्षणमपि तत्र न समन्वयते, अधर्मलक्षणाक्रान्तत्वाभावात्। अतः तत्र अधर्मत्वमप्यस्य नास्ति। प्रयोज्यस्य रागसत्त्वे तद्भोजने प्रवृत्तिः अन्यथा तु न। तर्हि तद् अनुष्ठेयमेव इति निर्बन्धो नास्ति। नाम विधिविषयः अस्ति चेदपि
तत्र विधिना इष्टसाधनत्वमपि न बोधितम्, अनिष्टसाधनत्वमपि न बोधितम्। नाम तत्र प्रवृत्तिः इति निवृत्तिस्सम्पादनीया विधिना निषेधेन इत्यपि अपहोमोत्तरकालेऽपि निवृत्तिस्सम्पादनीया इति किञ्चित् नास्ति। अपहोमात्तरं नियततया प्रवृत्तिस्सम्पादनीया इत्यपि नास्ति। तर्हि तत्र प्रवृत्तिः कथं स्यात्? विधिरस्ति चेत् प्रवृत्तिरपेक्षते किल इति चेत् रागसत्त्वे भोजने प्रवृत्तिः, अन्यथा तु न। यस्य इच्छस्य यस्य पुरुषस्य तत्र भोजने दीक्षितान्नभोजने रागः वर्तते सः प्रवर्तेत, दोषो नास्ति इत्युक्तं विधिनैव। यस्य तु इच्छा नास्ति सः तस्मात् निवर्तेत। एवं रीत्या अपि उपपादयितुं शक्यते। नानृतं वदेत् विवाहे अनृतं वदेत् इति वाक्यद्वय विषयीभूत अनृतवदनेऽप्येषैव रीतिराश्रयणीया। अत्र यद्यपि एकं दीक्षितान्नभोजनम् इत्येवम् उदाहृतं, यत्र यत्र अभ्युनज्ञा विधिर्भवति सर्वत्रापि इयमेव रीतिः इत्येवं। नानृतं वदेदिति रागप्राप्तस्य अनृतवदनस्य निषेधः नानृतं वदेदिति। पुनः तादृशनिषेधः अस्ति इति किञ्चित् कालावच्छेदेन विवाहे अनृतं वदेत् इति पुनः विध्यन्तरं प्रवृत्तं। विवाहे अनृतमुच्यते चेत् दोषो नास्ति इत्येव। अत्रापि नानृतं वदेदित्यनेन निषेधेन अनृतवदनत्वावच्छेदेन किं बोधितम् इति चेत् अनिष्टसाधनत्वं बोधितम्। विवाहे अनृतं वदेदिति इत्यनेन तु विवाहकालिक अनृतवदने अनिष्टसाधनत्वं यद् निषेधेन बोधितं तन्नास्ति इति उच्यते। अतः विवाहे अनृतकथनं धर्मोऽपि नास्ति अधर्मोऽपि नास्ति। अतः तत्र विधिः अस्ति इति कृत्वा नियततया प्रवर्तनीयमेव इति निर्बन्धो नास्ति। रागसत्त्वे प्रवृत्तिः, रागाभावे तु न प्रवृत्तिः इत्येवम्। अतः या रीतिः तत्र आक्षेपादिरीतिर्वा पुरुषाणां प्रवृत्तिः कथमिति रीतिर्वा धर्माधर्मादिविचारो वा अयं सर्वोऽपि दीक्षितान्नभोजनवदेव अत्रापि चिन्तनीयः इत्येवम्। प्रतिपादिता च ग्रन्थकृता धर्माधर्मलक्षणकथनावसरे प्राक् प्रकरणे अयं सर्वोऽपि विचारः चिन्तितः अस्ति। यदर्थं दीक्षितान्नभोजनविचारः प्रक्रान्तः तत्प्रयोजनमाह अतश्चेति। अन्तिमम् इदमस्ति। अतश्च निषेधविषयविषयकेन विधिना अभ्युनुज्ञा विधिरूपेण स्वविषये अनिष्टसाधनत्वाभावस्यैव आक्षेपात् तस्य च लौकिकवाक्ये प्रत्यक्षश्रुतिविरोधेन बाधितत्वात् प्रामाण्योपपत्ति। अयं सर्वोऽपि विचारः किमर्थमारब्धः इति चेत् तृप्तिकामः कलञ्जं भक्षयेत् इत्यस्य वाक्यस्य प्रामाण्यम् आपद्येत यदि बलवदनिष्ठाननुबन्धित्वं विद्यर्थः इति न स्वीक्रियते चेत् इत्येवम् आक्षेपः आसीत्। तादृश आक्षेपपरिहारार्थम् अयं सर्वोऽपि विचारः तथा इत्यादिना आरब्धः। उपोद्घातत्वेन आदौ किञ्चित् प्रमेयं निरूप्य विधिस्थले कथम्, अनन्तरं निषेधोत्तरविधिस्थले किम् आक्षिप्यते इत्येवं सर्वम् उक्त्वा विधिस्थले नाम उभयमपि यदि वैदिकं तर्हि तत्र श्रमः नास्ति। अस्माभिः उभयोः सार्थक्यार्थं किञ्चिदेवं कल्प्यते। यत्र तु एकं लौकिकमस्ति तर्हि तत्र प्रत्यक्षश्रुतिविरोधः वर्तते इति कृत्वा अप्रामाण्यं स्यादेव इत्येवम्। तत्रापि अभ्युनज्ञाविधिस्वरूपमेव ईषद्भाति। तृप्तिकामः कलञ्जं भक्षेत् इत्येवं। यदि तृप्तिं वाञ्छति तर्हि भोक्तुं शक्यते इत्येवं रीत्या। परन्तु इदं लौकिकं वाक्यम्, अभ्युनज्ञाविधिस्वरूपं लौकिकं वाक्यम् अस्ति इति कृत्वा अत्र अप्रामाण्यं भवत्येव। वैदिकस्थले तु तथा न इति एवं प्रदर्श्य अत्र लौकिकस्थले वक्तुम् अतश्च इत्यादि पङ्क्तिरारब्धा इत्येवम् अवतरणिका दत्ता अस्ति। यदर्थं दीक्षितान्नभोजनविचारः प्रक्रान्तः तृप्तिकामः कलञ्जं भक्षेदिति वाक्यस्य अप्रामाण्यं स्यात्, प्रामाण्यम् आपद्येत, तर्हि तत्र वारणरीतिः वक्तव्या अस्ति। तत्र वारणं यथा निरूप्यते तथा अन्यत्र निरूपयामश्चेत् हुतायाम् अपायाम् इत्यत्रापि सा स्यात् इति अनयोः वैलक्षण्यमपि प्रदर्शनीयम्। अतः प्रथमतः वैदिकस्थले विशेषतः वैलक्षण्यप्रदर्शनपूर्वकतयैव लौकिकस्थले उच्यते। अतः
प्रयोजनमत्र निरूप्यते इत्येवम् अंशः अत्र उक्तः। यद्वा एवम् अवतरणीयम् अतश्चेति ग्रन्थः एवं वा अवतारयितुं शक्यते। ननु दीक्षितान्नभोजनोपन्यासः तव प्रतिकूलः एव। तद्वाक्यद्वयदृष्टान्तेन न कलञ्जं भक्षेत् तृप्तिकामः कलञ्जं भक्षेदिति वाक्यद्वयस्यापि प्रामाण्यापत्तेः दुर्वारत्वात् इत्यत आह अतश्चेति। सम्यक् अवतारितम्। दीक्षितान्नभोजनोपन्यासः इदानीं मीमांसकेन कृतः। अयमत्यन्तमननुकूलः अस्ति। प्रकृते एवम् अयं दृष्टान्तः नैव आनेयः, यतोहि तृप्तिकामः कलञ्जं भक्षेदित्यंशः अत्र निरूपितः आसीत्। तृप्तिकामः कलञ्जं भक्षेदिति एतादृशे अंशे निरूप्यमाणे अत्र अस्मिन् अंशे प्रामाण्यम् अस्माभिर्वारणीयमित्यासीत्। दीक्षितान्नभोजनविषयः मध्ये आनीतः उपोद्घातत्वेन। अयं दृष्टान्तः सम्यक् समर्थितः अस्ति। अनिष्टसाधनत्वाभावस्य आक्षेपः हुतायम् अपायमित्यस्य अस्ति। अतः पूर्वोत्पन्ने निषेधे नाम पूर्वोत्पन्ने निषेधे इति न क्षन्तव्यः, पूर्वं यज्ञानं जातं निषेधेन यज्ञानं जातम् अनिष्टसाधनत्वज्ञानं तत्र अप्रामाण्यम् आक्षिप्यते इत्यादि यः अंशः उक्तः सः सर्वोऽपि प्रतिवादिनाम् अनुकूलः एव जातः, मीमांसकस्य अननुकूलः एव अस्ति। अतः तव प्रतिकूलः एव, तव नाम मीमांसकस्य। किमर्थम्? न कलञ्जं भक्षेत् तृप्तिकामः कलञ्जं भक्षेदिति वाक्यद्वयस्यापि तद्वाक्यद्वयदृष्टान्तेन प्रामाण्यापत्तेः यथा भवता न दीक्षितस्यान्नमश्नीयात् न हुतायाम् अपायां दीक्षितस्यान्नमश्नीयात् इत्यत्र व्यवस्था प्रतिपादिता, यया रीत्या व्यवस्था प्रतिपादिता सा व्यवस्था अनयोरपि वाक्ययोः मयापि वक्तुं शक्यते इति वाक्यद्वयस्यापि प्रामाण्यमेव स्यात्। अतः मीमांसकस्य पुनः श्रमः एव अस्ति तृप्तिकामः कलञ्जं भक्षेदिति वाक्यस्य प्रामाण्यमापन्नमिदानीम्। निषेधेन यदनिष्टसाधनत्वम् आक्षिप्तं तत् तृप्तिकामपुरुषस्य न, यथा पपाहोमोत्तरकाले अनिष्टसाधनत्वं नास्ति इत्युच्यते, तद्वदत्र पुरुषमादायोच्यते। तृप्तिकामपुरुषस्य कलञ्जभक्षणे अनिष्टसाधनत्वं यन्निषेधेन आक्षिप्तं तन्नास्ति इत्येवम् अनेन तृप्तिकामः कलञ्जं भक्षेदित्यनेन विधिना उन्नीयते। तर्हि तृप्तिकामेन यत् कलञ्जं भुज्यते सः धर्मोऽपि नास्ति अधर्मोऽपि नास्ति इत्येवं रीत्या वाक्यस्य प्रामाण्यं स्यादेव किल इति जिज्ञासायां तद्दुर्वारत्वात् इत्यतः अतश्चेति। निषेधोत्तरविधिसत्तास्थले निरुक्तरीतेरेव आश्रयणीत्वादित्यर्थः। अयं दृष्टान्तः मया पूर्वमेव व्यतिरेकेण प्रदर्शितः। तत्र तावत् वेदत्वादेव उभयोरिष्यते, अत्र न एवं वक्तुम्। तस्य निषेधविषयविषयकेन विधिना अभ्युनुज्ञा विधिरूपेण स्वविषये अनिष्टसाधनत्वाभावस्यैव आक्षेपात् तत्र तथा इष्यते। उभयमपि एतद् अस्ति, किमस्ति, वैदिकमस्ति। तस्य च लौकिकवाक्ये प्रत्यक्षश्रुतिविरोधेन वैदिकवाक्ययोः विरोधः कथञ्चित् परिहर्तव्यः एव समप्रमाणत्वात्। लौकिकवाक्यं चेत् तत् त्यक्तुमपि शक्यते इत्येवम् अभिप्रायेण ग्रन्थः अवतारणीयः इत्येवम् उक्तम्। अतश्चेति निषेधोत्तरविधिसत्तास्थले निरुक्तरीतेरेव आश्रयणीयत्वात् एवम् अस्माभिर्निरूपितम्। उक्तमर्थं संक्षेपेण दर्शयति निषेधविषये इति। निषेधविषयविषयकेण विधिना अभ्यनुज्ञाविधिरूपेण इत्यस्ति। तस्य निषेधस्य विषयः दृष्टान्ते दीक्षितान्नभोजनं, दाष्टान्तिके कलञ्जभक्षणम्। कलञ्जभक्षणस्यैव विशेषतः विचारः प्रक्रान्तः। तस्मात् तद्दार्ष्टान्तिकं। दीक्षितान्नभोजनं मध्ये व्यतिरेकेण तत्र निरूपितमस्ति, अतः दीक्षितान्नभोजनं दृष्टान्तः अस्ति। अतः उभयथापि इदं नेतुं शक्यते। दृष्टान्ते दीक्षितान्नभोजनं निषेधस्य विषयः, दार्ष्टान्तिके कलञ्जभक्षणं। न दीक्षितस्यान्नमश्नीयात् नातिरात्रे न कलञ्जं भक्षेदित्येवं रीत्या तद्विषयकविधि निषेधस्य विषयः यः स एव विषयः यस्य कः। वपायां हुतायां दीक्षितस्यान्नमश्नीयात् इति दीक्षितान्नभोजनस्थले दृष्टान्ते, दार्ष्टान्तिके तृप्तिकामः कलञ्जं भक्षेदिति विधिः इति च। तेन इत्यर्थः निषेधविषयविषयकेण विधिना अभ्युनुज्ञा विधीति।
प्रमाणान्तरप्रमित अनिष्टसाधनत्वस्य तदभावावधारणमात्रफलको विधिरभ्युनज्ञाविधिः तद्रूपेण इत्यर्थः। अभ्युनज्ञाविधेः तटस्थं लक्षणं प्रमाणान्तरेण यत्र अनिष्टसाधनत्वं प्रतिपन्नं नाम अवधारितं ज्ञातमित्यर्थः। प्रमाणान्तरेण यत्र अनिष्टसाधनत्वं ज्ञातमस्ति तादृश अनिष्टसाधनत्वस्य यः अभावः तदभावः प्रमाणान्तरप्रमित अनिष्टसाधनत्वाभाव अवधारणमात्रफलकः विधिः। अनिष्टसाधनत्वाभावस्य अवधारणं यादृशविधेः फलमस्ति तदेव यादृशविधेः फलमस्ति सः विधिः अभ्युनज्ञाविधिः इत्युच्यते तद्रूपेण। इत्येवं सामान्यतः अत्र अर्थः निरूपितः। अभ्युनज्ञाविधेः स्वरूपमपि निरूपितम्। स्वविषये दीक्षितान्नभोजने कलञ्जभक्षणे च प्रत्यक्ष स्वविषये अनिष्टसाधनत्वाभावस्यैव आक्षेपादित्यत्र स्वविषयः नाम एतद् अत्र निरूपितं। स्वविषयः नाम कः अत्र दीक्षितान्नभोजने कलञ्जभक्षणे अनिष्टसाधनत्वाभावस्य। एवं दीक्षितान्नभोजनकलञ्जभक्षणयोः उभयोरपि साम्यं प्रदर्श्य कलञ्जभक्षणे तदन्नभोजनापेक्षया भेदं प्रदर्शयन् तृप्तिकामः कलञ्जम् इति वाक्यस्य अप्रामाण्यं निरूपयति तस्य च इत्येवम्। अनन्तरं तत्र तस्य च लौकिकवाक्य इत्यनेन दृष्टान्तदार्ष्टान्तिकयोर्भेदः अस्ति इत्यंशः प्रदर्श्यते इति अस्ति। तदपि कथम् इति अत्र निरूपितम्। कलञ्जभक्षणे तदन्नभोजनापेक्षया भेदं प्रदर्शयन् कलञ्जभक्षणे तदन्नभोजनापेक्ष दीक्षितान्नभोजनापेक्ष भेदं प्रदर्शयन् अनयोः महद्भेदः अस्ति। यद्यपि साम्यं प्रदर्शितं परन्तु एषद् अस्ति अत्र भेदः इति तादृशभेदप्रदर्शनपूर्वकतया तृप्तिकामः कलञ्जं भक्षेदिति लौकिकस्य वाक्यस्य किम् अप्रामाण्यं निरूपयति। अस्य वाक्यस्य अप्रामाण्यं कथम् अत्र वक्तव्यम् इत्यंशः निरूप्यते तस्य चेति अनिष्टसाधनत्वाभावस्य इत्यर्थः इति। तस्य इत्यस्य अनिष्टसाधनत्वाभावस्य अस्य बाधितत्वादित्यत्र अन्वयः। तस्य च बाधितत्वात् तस्य च नाम अनिष्टसाधनत्वाभावस्य लौकिकवाक्ये प्रत्यक्षश्रुतिविरोधेन बाधितत्वात् अनिष्टसाधनत्वं न कलञ्जं भक्षेदिति प्रत्यक्षश्रुत्या अवधारितमस्ति। अतः इदानीं यद् अभ्युनज्ञविधिस्वरूपम् उक्तं तृप्तिकामः कलञ्जं भक्षेदिति तस्य तेन अवधारितमिदनिष्टसाधनत्वाभावः अवधारितः यः सः प्रत्यक्षश्रुतिविरोध तत्र प्रत्यक्षश्रुत्या विरोधः अस्ति तस्य इति कृत्वा सः बाधितः इत्येव। अतः बाधितत्वादिति इत्यत्र तस्य अन्वयः अस्ति इत्येव। अनिष्टसाधनत्वाभावस्य तस्य बाधितत्वादित्यत्र अन्वयः। लौकिकवाक्ये तृप्तिकामः कलञ्जं भक्षेदित्यादि तद्वाक्ये प्रत्यक्षश्रुतिविरोधेन कलञ्जभक्षणे अनिष्टसाधनत्वबोधक न कलञ्जं भक्षेदिति प्रत्यक्षवेदवाक्यविरोधेन कलञ्जभक्षणे अनिष्टसाधनत्वबोधकं वाक्यं न कलञ्जं भक्षेदिति वाक्यं तादृशप्रत्यक्षवेदवाक्येन सह विरोधः अस्ति इति कृत्वा बाधितत्वात् इति। एवञ्च दीक्षितान्नभोजनविषयकविधिनिषेधवाक्ययोः दीक्षितान्नभोजनविषयकः यः विधिः दीक्षितान्नभोजनविषयकः यः निषेधः तादृश उभयोरपि वाक्ययोः श्रुतिरूपत्वेन निरुक्तरीत्या उभयोरपि प्रामाण्यं सेत्स्यति। कलञ्जभक्षणविषयकविधिनिषेधवाक्ययोः मध्ये विधिवाक्यस्य लौकिकत्वेन तस्य प्रत्यक्षश्रुतिविरोधेन बाधितार्थबोधकत्वात् प्रामाण्यं निराबाधं सिद्ध्यति इति भावः। वैलक्षण्यं प्रदर्श्य निरूप्यते। दीक्षितान्नभोजनविषयकविधिनिषेधवाक्यद्वयम् अनयोः उभयोरपि किमस्ति श्रुतिरूपत्वमस्ति इति कृत्वा कस्यापि श्रुतिवाक्यस्य वैयर्थ्यं नेष्यते इति निरुक्तरीत्या उभयोरपि प्रामाण्यम् अस्माभिः स्वीक्रियते। निषेधवाक्यम् अपाहोमात् पूर्वविषयकत्वेन प्रमाणं
अभ्युनज्ञवाक्यम् अपहोमोत्तरकाले अनिष्टसाधनत्वाभावबोधकत्वेन प्रमाणम् इत्येवम् उभयोः अपि वाक्ययोः प्रामाण्यं सिद्ध्यति चेत् सिद्ध्यति। एवम् अत्र नास्ति कलञ्जभक्षणस्थले। किमर्थं? कलञ्जभक्षणविषयकविधिनिषेधवाक्ययोर्मध्ये विधिवाक्यस्य विधिवाक्यं नाम तृप्तिकामः कलञ्जं भक्षयेत् इति विधिवाक्यम्। अत्र निषेधः वेदः अस्ति, विधिवाक्यं लौकिकमस्ति। अतः विधिवाक्यस्य लौकिकत्वेन तस्य प्रत्यक्षश्रुतिविरोधेन प्रत्यक्षया श्रुत्या नाम अनिष्टसाधनत्वं कलञ्जभक्षणत्वावच्छेदेन अवधारितम्। अतः तत्र तृप्तिकामपुरुषसम्बन्धित्वेन अनिष्टसाधनत्वाभावः बुध्यते इति वक्तुं न शक्यते, प्रत्यक्षश्रुतिविरोधः अस्ति इति कृत्वा। अतः अयं विधिः विशेषविधिः, निषेधः सामान्यनिषेधः, विशेषविधिना सामान्यनिषेधस्य सङ्कोचः इष्यते इत्यादि किमपि अत्र न भवति। किमर्थम्? अहं सर्वांशे लौकिकमस्ति वाक्यम्। अतः तस्य प्रत्यक्षश्रुतिविरोधेन बाधितार्थबोधकत्वात् निषेधेन अनिष्टसाधनत्वम् अवधारितं, विधिवाक्येन तु अनिष्टसाधनत्वाभावः वक्तव्यः निषेधविषयविषयकत्वात् इति कृत्वा तत्र प्रबलप्रमाणावधारित अंश अभावबोधकत्वम् आपन्नं, स च अंशः दुर्बलेन प्रमीयते इति कृत्वा बाधितार्थबोधकत्वमेव भवति इति कृत्वा अप्रामाण्यं सिद्ध्यत्येव निराबाधम्। तत्र ईषदपि श्रमः नानुभूयते। अप्रामाण्यनिरूपणे ईषदपि श्रमः नास्ति इत्येवं बाधरहिततयैव सिद्ध्यति इत्येवं। ततः अप्रामाण्योपपत्तिरिति। तृप्तिकामः कलञ्जं भक्षेदिति लौकिकवाक्यस्य तत्त्वोपपत्तिरित्यर्थः। तृप्तिकामः कलञ्जं भक्षेदिति लौकिकवाक्यस्य अप्रामाण्योपपत्तिः। कस्य अप्रामाण्योपपत्तिः इति चेत् तृप्तिकामः कलञ्जं भक्षेदित्यस्य वाक्यस्य अप्रामाण्योपपत्तिः इत्यर्थः। अतः न तावत् बलवदनिष्ठ अनुबन्धित्वं लिङ्गर्थः। एवञ्च निरुक्तलौकिकवाक्यस्य प्रामाण्यवारणार्थमपि बलवदनिष्ठ अननुबन्धित्वस्य लिङ्वाच्यत्वं प्रति आशा न कार्या तार्किकैः इत्येतत् प्रघट्टकार्थः। आहत्य एतावद् यद् निरूपितम्, इष्टसाधनत्वाक्षेपः क्व क्रियते, अनिष्टसाधनत्वाभावस्य आक्षेपः विधिना क्व क्रियते इत्यादि यद्यद् निरूपणम्, अस्य सर्वस्यापि निरूपणस्य मूलं किम् इति चेत् तृप्तिकामः कलञ्जं भक्षेदित्यस्य वाक्यस्य प्रामाण्यपरिरक्षणं, प्रामाण्यवारणं। यदि मीमांसकेन अन्येनैव मार्गेण तस्य वाक्यस्य प्रामाण्यं वारयितुं शक्यते चेत् बलवदनिष्ठाननुबन्धित्वे अस्माभिः लक्षणं किमर्थं, शक्तिः किमर्थं ग्राह्या? किम् आपादितं? बलवदनिष्ठाननुबन्धित्वे यदि शक्तिर्न स्वीक्रियते तर्हि लौकिकस्य वाक्यस्य प्रामाण्यमापद्येत इत्युक्तम्। अस्माभिरन्यथापि इदानीं परिहृतमस्ति। तर्हि तत्र लक्षणायाः शक्तेः अपेक्षैव नास्ति। एवञ्च निरुक्तलौकिकवाक्यस्य प्रामाण्यवारणार्थमपि, निरुक्तलौकिकवाक्यं तृप्तिकामवाक्यं, तत्र प्रामाण्यम् आपद्येत, अतस्तद्वारणार्थं बलवदनिष्ठ अननुबन्धित्वे लिङ्वाच्यत्वं कल्पनीयमेव इति या आशा, बलवदनिष्ठ अननुबन्धित्वस्य लिङ्वाच्यत्वं प्रति या आशा अस्ति, अत्यन्तम् उत्सुकता इच्छाया वर्तते, इदमेवमेव स्वीकार्यम् इति या आशा सा न कार्या, सा नैव युज्यते तार्किकैः इत्येतत् प्रघट्टकार्थः। बलवदनिष्ठ अननुबन्धित्वं न लिङ्गर्थः इति प्रक्रान्तम् अर्थम् उपसंहरति। अतः न तावत् बलवदनिष्ठ अननुबन्धित्वं लिङ्गर्थः इति। न तावत् बलवदनिष्ठ अननुबन्धित्वं लिङ्गर्थः इत्यन्तिमा पङ्क्तिः। तत्र शक्तेः अपेक्षा नास्त्येव इति प्रक्रान्तः यः अर्थः स उपसंहारः क्रियते इत्येवम् आहत्य बलवदनिष्ठ अनुबन्धित्वे शक्तिर्ग्राह्य प्रवृत्तौ उपयोगः अस्ति इति कृत्वा इत्येकं न स्वीक्रियते चेत् अन्यत्र दोषः भवति इत्यपरः अंशः उक्तः। तदुभयमपि अस्माभिर्वारितम्। तस्मात् तत्र शक्तेः अपेक्षा अस्ति इति निर्बन्धः नास्ति इत्यंशः सिद्ध्यति इति तत्र निरूपितं। तदुत्तरकाले मूले कृतिसाध्यत्वस्य लिङ्गर्थत्वं नापेक्षते इति निरूप्यते। अनन्तरम् इष्टसाधनत्वस्य अपि अग्रे वारणं क्रियते इत्येवमस्ति ग्रन्थः। तद् अग्रिमकक्षायां पश्यामः। नमस्कारः।